सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते। नारायणीयं दशक 22 दशक 22 अजामिलोपाख्यानम्। अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपथान् गृहाश्रमी गुरोर्गिरा काननमेत्य दृष्टवान् सुधृष्टशीलां कुलटां मदाकुलाम्। स्वतः प्रशान्तोऽपि तदा हृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः दधौ भवन्नामयुते सुते रतिम्। समृत्युकाले यमराजकिङ्करान् भयङ्करान् स्त्रीनभिलक्षयन् भिया पुरामनाक्त्वत्स्मृतिवासनाबलात् जुहावनारायणनामकं सुतम्। दुराशयस्यापि तदा त्वनिर्गत त्वदीयनामाक्षरमात्र वैभवात् पुरोऽभिपेतुर्भवदीयपार्षदाः चतुर्भुजाः पीतपटा मनोहराः। अमुञ्च सम्पाश्य विकर्षतो भटान् विमुञ्चतेत्यारुरुधुर्बलादमी निवारितास्ते च भवज्जनैस्तदा तदीयपापं निखिलं न्यवेदयन्। भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि भो दण्डनमस्ति पण्डिताः न निष्कृतिः किं विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे। श्रुतिस्मृतिभ्यां विहिता व्रतादयः पुनन्ति पापं न लुनन्ति वासनाम् अनन्तसेवा तु निकृन्तति द्वयीम् इति प्रभो त्वत्पुरुषा बभाषिरे। अनेन भो जन्मसहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रहीन्नाम भयाकुलो हरेरिति प्रभो त्वत्पुरुषा बभाषिरे। नृणाम बुद्ध्यापि मुकुन्दकीर्तनं दहत्यघौघान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे। इतीरितैर्याम्यभटैरपाश्रुते भवद्भटानां च गणे तिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ। स्वकिङ्करावेदनशङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्या न शिशिक्षदुच्चकैः सदेव वातालयनाथ पाहि माम्। नारायण अखिल गुरो भगवन् नमस्ते।